श्री गुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रथमाध्यायस्य चतुर्थः पादः। तत्र प्रथमम् अधिकरणं नामधेय प्रामाण्याधिकरणम्। अस्मिन् पादे वैदेकदेशभूतानां नामधेयानां प्रामाण्यं निरूप्यते। प्रथमे पादे विधिवाक्यानां प्रामाण्यं निरूपितं। द्वितीये वाक्ये अर्थवादवाक्यानां प्रामाण्यं निरूपितं। चतुर्थे तु मंत्राणां प्रामाण्यम् एवं स्मृत्या द्वितीये पादे एव मंत्राणां प्रामाण्यं निरूपितं। तृतीये तु स्मृत्याचाराणां प्रामाण्यं निरूपितं। तत्र एतेषां सर्वेषां वाक्यरूपत्वात् आदौ तेषां प्रामाण्यं निरूप्य अधुना शब्दरूपाणां पदरूपाणां नामधेयानां प्रामाण्यम् अस्मिन् पादे निरूप्यते। अत्रापि प्रामाण्यविचारः एव प्रवर्तते इति कृत्वा अध्यायसङ्गतिः सिद्ध्यति। अत्र आदौ वार्तिककारमतानुसारेण नामधेयानां प्रामाण्यम् अस्ति न वा इति चिन्त्यते। अत एव अत्र किं लिखितं, चतुर्थपादस्य प्रथमाधिकरणं वार्तिककार उन्नीतम् आरचयति इति लिखितम्। अस्य अयम् अभिप्रायः वर्तते, भाष्यकाराः आदौ चतुर्थपादस्य आरंभे उद्भिदा यजेत पशुकामः इति वाक्यम् उल्लिख्य अत्र विद्यमान उद्भिद शब्दस्य गुणसमर्पकत्वं वा अथवा कर्मनामधेयत्वं वा इति भाष्यकाराः विचारम् अकुर्वन्। परन्तु वार्तिककाराः प्रथमे अधिकरणे नामधेयानां प्रामाण्यम् अस्ति न वा इत्येव विचारं करोति। कुतः? एवं विचारे क्रियमाणे एव अध्याय संगति सिद्धिः भवति। अन्यथा साक्षात् गुणसमर्पकत्वं वा द्रव्यसमर्पकत्वं वा इति विचारे क्रियमाणे उद्भिदादि शब्देषु प्रामाण्य विचारः न कृतः, प्रत्युत अन्यः एव विचारः प्रवर्तितः इति भवेत्। तन्मास्तु इति विचिन्त्य वार्तिककाराः आदौ करिष्यमाणस्य विचारस्य उपोद्घाततया एवं अध्याय संगति सिद्ध्यर्थञ्च प्रथमे अधिकरणे नामधेयानां प्रामाण्यम् अस्ति न वा, अस्ति चेत् कया विधया प्रामाण्यम् इति विचारं करोति। तत्र प्रथमः श्लोकः, उद्भिदादिपदं धर्मे किममानम् उत प्रमा विध्यर्थवादमन्त्रांशेष्वनन्तर्भावतो नम अंतर्भावो विधा उद्भिदा यजेतेति दृश्यते नामत्वेनान्वयो वाक्ये वक्ष्यते तः प्रमैव तत् इति द्वितीयः श्लोकः। अस्य अर्थः, उद्भिदा यजेत, बलभिदा यजेत, विश्वजिता यजेत इत्येवं समाम्नायते इत्येवं वाक्यानि विधिवाक्यानि श्रूयन्ते। तत्र एतेषु विधिवाक्येषु उद्भिदादिपदं न धर्मे प्रमाणम्। कुतः? प्रमाणत्वेन अभिमतेषु त्रिषु वेद विभागेषु अनन्तर्भावात्। इतः पूर्वं त्रिषु पादेषु केषाञ्चिद् वाक्यानां प्रामाण्यं धर्मे निरूपितं। केषाम् इत्युक्ते विधिवाक्यानां
अर्थवादवाक्यानाम् एवं मन्त्राणां च वेद अंशभूतानाम् एतेषां धर्मे प्रामाण्यं निरूपितम्। एतेषु त्रिषु विभागेषु अस्य क्वापि अन्तर्भावः न भवति नामधेयस्य इति पूर्वपक्षी विचिन्त्य वदति। प्रमाणत्वेन अभिमतेषु त्रिषु वेद विभागेषु अनन्तर्भावात् एतेषां न धर्मे प्रामाण्यं विद्यते। तस्यैव विवरणं करोति। तथा हि विधिः साक्षात् प्रमाणं धर्मे अर्थवाद मंत्रौ तु विध्यन्वयेन तत्र न तावत् उद्भिदादिपदं विधौ अंतर्भवति। प्रथमः प्रकारः यः उक्तः तत्र न अंतर्भवति। इत्युक्ते विधिरूपम् अस्य न सिद्ध्यति नामधेयस्य। तत्र तत्र इत्युक्ते उक्तेषु विभागेषु प्रथमः यः विभागः विधिः तत्र न तावत् उद्भिदादिपदं विधौ अंतर्भवति। कुतः? विध्यर्थरूपायाः भावनायाः अंशेषु भाव्य करण इति कर्तव्यतारूपेषु कस्यापि अवाचकत्वात् नामधेयस्य विधौ अंतर्भावः चेत् एतेषु त्रिषु कस्यचित् अयं शब्दः उद्भिदादि शब्दः वाचकः स्यात्, परन्तु कमपि प्रकारं न बोधयति। उद्भिदादि शब्दः किं भाव्यं बोधयति वा, किं करणं बोधयति वा, अन्ततो गत्वा इति कर्तव्यतां वा बोधयति वा? नैव बोधयति। तदेव वक्ति विध्यर्थरूपायाः भावनायाः अंशेषु त्रिषु भाव्य करण इति कर्तव्यतारूपेषु त्रिषु विभागेषु कस्यापि अवाचकत्वात् अबोधकत्वात् भवतु विधौ अंतर्भावः नास्ति। अर्थवादे नास्ति इति वदति। नापि अर्थवादत्वमस्य। कुतः? स्तुतिबुद्धेः अभावात्। उद्भिदा इति श्रुत्वा कापि स्तुतिः न प्रतीयते। यथा वायव्यं श्वेतमालभेत इति विधिवाक्यानन्तरं विद्यमान अर्थवादस्य श्रवणेन वायुर्वीक्षेपिष्टा इत्यादि श्रवणेन स्तुतिबुद्धिः उत्पद्यते। तथा उद्भिदा इति श्रुत्वा अस्माकं स्तुतिबुद्धिः न जायते। अतः अर्थवादेपि अंतर्भावः न भवति। नापि अर्थवादत्वं स्तुतिबुद्धेः अभावात्। नापि मन्त्रत्वं। पश्यन्तु, अर्थवादत्वं न युज्यते इत्युक्तं। सम्यक् स्तुतिबुद्धिः न जायते, मन्त्रत्वं वक्तुं शक्यते किल? तत्र तु क्वचित् अर्थान्तर प्रतिपादकेपि वाक्ये मन्त्रत्वम् अस्ति। अस्माभिः क्वचित् एवं पठितमस्ति किल? प्रयोग समवेत अर्थस्मारकं भवति मन्त्रः इति उक्तं। क्वचित् प्रयोग समवेत अर्थस्मारकं न भवति चेदपि सः मन्त्रः भवितुमर्हति। कुतः इत्युक्ते शिष्टानां मन्त्रत्वेन तस्य प्रयोगः वर्तते इति कृत्वा इति विभागः क्वचित् प्रदर्शितः। अर्थात् अयम् अभिप्रायः गृहीतः वा? प्रयोग समवेतः सम्यक् प्रयोग असमवेत स्मारकः अपि मन्त्रः कदाचित् भवति, अथवा तस्य मन्त्रस्य अर्थः एव न भवति। सम्यक् गृहीतं। पश्यन्तु, ऐन्द्रिया गार्हपत्यम् उपतिष्ठते इत्यत्र गार्हपत्यप्रकाशकः मन्त्रः। पश्यन्तु, विपरीतमुच्यते। इन्द्रप्रकाशकः मन्त्रः गार्हपत्याङ्गम् इत्युच्यते। तत्र प्रयोग समवेत अर्थप्रकाशकत्वं तस्य मन्त्रस्य न सिद्ध्यति, अथापि तस्य विनियोगः क्रियते। क्वचित् किमपि अर्थं न प्रकाशयति, अथापि मन्त्रः इति व्यवहारः वर्तते शिष्टप्रयोगात्।
वौषडादीनां मन्त्रत्वव्यवहारः दृश्यते किल, वौषट् इति, तस्य कः अर्थः अस्ति? कोऽपि अर्थः नास्ति, अथापि मन्त्रः अयम् इति प्रयोगः वर्तते। तद्वत् उद्भिदा इत्यादीनां मन्त्रत्वव्यवहारः अस्तु इति कः पृच्छेत्? पूर्वपक्षी पृच्छति। पूर्वपक्षी वदति एवं भवता पृच्छेता, परन्तु तथा नास्ति, अस्य मन्त्रत्वमपि न भवति इति निरूपणीयं पूर्वपक्षिणा। तदेव आरभते, नापि मन्त्रत्वं। कुतः मन्त्रत्वं नास्ति? अयं मन्त्रः इति कथयितुं कानिचन चिह्नानि भवन्ति। अयं कश्चन मन्त्रः इति बोधयितुं तत्र चिह्नं भवति। किं तत्? पश्यन्तु, उत्तमपुरुषादीनां मन्त्रलिङ्गानाम् अभावात्। उत्तमपुरुषप्रयोगा उत्तमपुरुषादि तत्र चिह्नं भवति। तत् कथम् इति अग्रे निरूप्यते, पृथक् वक्तव्यमिति नास्ति। तथा च उक्तं, पश्यन्तु, मन्त्रलिङ्गानि कानि वर्तन्ते, अयं मन्त्रः इति बोधयितुं तत्र लिङ्गं किञ्चित् भवति। तत् किम् इति प्रतिपाद्यते। उत्तमामन्त्रणास्यन्तत्वान्त रूपाद्यभावतः मन्त्रप्रसिद्ध्यभावाच्च मन्त्रतैषां न युज्यते। शास्त्रदीपिकायां विद्यमानः अयं श्लोकः वर्तते। पश्यन्तु, क्वचित् मन्त्रे निर्वपामि स्योनन्ते सदनं कृणोमि इति, कृणोमि निर्वपामि इत्यत्र उत्तमपुरुषप्रयोगः भवति चेत् अयं मन्त्रः इति वक्तुं शक्यते। तर्हि इदम् एकं लिङ्गम्, उत्तमपुरुषप्रयोगः तत्र लिङ्गं भवति। अर्थः गृहीतः किल? गृहीतवान्। श्लोके आदौ उत्तम इति वर्तते किल, तस्यैव अर्थः। अग्नये जुष्टं निर्वपामि इति उत्तमपुरुषः। अनन्तरम् आमन्त्रण इति वर्तते, कामचार अनुज्ञा इति। तत्र उदाहरणम्, अग्ने यशस्विनि यशसे ममर्पजेन्द्रावति इति वर्तते किल, स एव मन्त्रः उदाहरणं भवति। अत्र अर्पय इति वर्तते आमन्त्रणं, कामचार एवं कुरु, अथवा एवं इदं श्रुत्वा कर्तुमपि शक्यते, त्यक्तुमपि शक्यते इति वर्तते। इदमपि एकं लिङ्गम्। अनन्तरम् उर्वी चासि वस्वी चासि असि असि इति वर्तते। पश्यन्तु, अस्यन्त इति श्लोके निर्दिष्टं वर्तते। तेन किम् अवगम्यते? अयम् एकः मन्त्रः इत्यवगम्यते असि प्रयोगात्। अस्यन्त, अनन्तरम् अस्यन्त त्वान्त, त्वा शब्दः भवति। इषे त्वा ऊर्जे त्वा इत्येतत् त्वा त्वा इति वर्तते किल, त्वान्त प्रयोगः अपि लिङ्गं भवति मन्त्रस्य विषये। एतादृश लिङ्गेषु एकमपि लिङ्गम् अत्र नास्ति उद्भिदा इत्यत्र। किञ्च मन्त्रप्रसिद्ध्यभावाच्च, क्वचित् एतादृश लिङ्गाभावेपि मन्त्रव्यवहारः शिष्टानां वर्तते इति कृत्वा मन्त्राः इति अङ्गीक्रियन्ते। एतादृश चिह्नं नास्ति, यद्यपि लिङ्गं नास्ति, अथापि अयं मन्त्रः इति अङ्गीक्रियते। तत्र कथम् अस्य मन्त्रत्वम् इति चेत् मन्त्रव्यवहारादेव, शिष्टानां मन्त्रव्यवहारादेव इति निरूपितं वर्तते। तदपि अत्र नास्ति इति बोधयति मन्त्रप्रसिद्ध्यभावाच्च इति। मन्त्रप्रसिद्ध्यभावाच्च एतेषां मन्त्रता मन्त्रत्वं न युज्यते इत्यर्थः। तदेव वदति आदिशब्देन इतोपि वर्तन्ते लिङ्गानि। किमिति? आशीः देवता प्रतिपादनादयः आशीः, एवं देवता प्रतिपादन शब्दाः भवन्ति। तदपि लिङ्गं भवति। तेषु सर्वेषु लिङ्गेषु एकमपि लिङ्गम् अत्र नास्ति इत्यभिप्रायः। एवमादि अन्तर्भा पश्यन्तु किमुक्तम्? आदिशब्देन
आशीर्देवता प्रतिपादनादयः एवमादि अनन्तर्भावात् एवमादिषु अयं न अन्तर्भवति इति कृत्वा अमानं न प्रमाणम् उद्भिदादि नामधेयानां प्रामाण्यं नास्ति धर्मे इति पूर्वपक्ष। एवं प्राप्ते न प्रामाण्यं वर्तते। कथं? विध्यंशे करणे अंतर्भावात्। विध्यंशे करणे अंतर्भावात् त्रिषु न अंतर्भवति इति उक्तं। पूर्वपक्षिणा किञ्चित् उक्तम् आसीत्। किमिति? भाव्य करण इति कर्तव्यता रूपेषु क्वचिदपि अंतर्भावो नास्ति इति करणे अंतर्भावः वर्तते। करणे अंतर्भावात् यद्यपि लिङ् पदेन सह समान पदोपात्तः यजि धात्वर्थः करणं तथापि तस्य यजेः नामत्वेन उद्भिदादि पदम् अन्वयति। कदाचित् प्रश्नः स्यात् एवं। कः प्रश्नः? स्वर्गकामो यजेत इत्यत्र लिङ् पदेन समान पदोपात्तं यत् यः धात्वर्थः तस्यैव किल करणत्वं। पश्यन्तु, अस्माभिरपि तथैव उक्तं। समान पदश्रुत्या धात्वर्थस्य भावना करणत्वम् इति उक्तं। तर्हि धात्वर्थस्यैव किल करणत्वं। भिन्न पदोपात्तस्य उद्भिदादेः कथं करणत्वेन अन्वयः? प्रश्नः अवगतः वा? अवगतः इति प्रश्नः। पश्यन्तु, पुनः उच्यते यजेत इत्यत्र विधि प्रत्ययः यस्मिन् पदे वर्तते तत्रैव यजि धातुः अपि वर्तते। तर्हि उभयोः समान पदत्वं वर्तते इति कृत्वा समान पदश्रुत्या भावनायाः करणाकाङ्क्षायां धात्वर्थस्यैव करणत्वेन अन्वयः उक्तः चेत् पुनः भिन्न पदोपात्तस्य उद्भिदादि शब्दार्थस्य कथं करणत्वेन अन्वयः इति प्रश्नः भवेत्। तत्र इदम् अवगन्तव्यं। धातोः एव करणत्वं, धात्वर्थस्यैव करणत्वं। तादृश धात्वर्थः यः अस्ति तस्यैव परिच्छेदकः भवति अयं शब्दः। तदेव अत्र उच्यते। यद्यपि लिङ् पदेन सह समान पदोपात्तः यजि धात्वर्थः करणं तथापि तस्य यजेः नामत्वेन उद्भिदादिपदम् अन्वेति। तथा च धात्वर्थ परिच्छेदकत्वेन न तु अयम् उद्भिद अर्थः यः अस्ति सः भिन्नकरणत्वेन अन्वेति। करणद्वयम् इति न मन्तव्यम्। यः धात्वर्थः स एव करणं भवति, तस्यैव धात्वर्थस्य परिच्छेदकः भवति अयम् उद्भिद शब्दः इति उच्यते। तस्य यजेः नामत्वेन उद्भिदादि पदम् अन्वेति। तस्मात् प्रमाणं। कथं प्रमाणं? धात्वर्थ परिच्छेदकत्वेन नामधेयस्य प्रामाण्यं वर्तते इति एतावता इदम् अधिकरणं निरूपितम्। श्लोकः पठ्यते। उद्भिदादिपदं धर्मे किम् अमानम् उत प्रमा। उद्भिदादिपदं धर्मे प्रमाणं भवति वा अथवा न भवति इति संशयः। उत प्रमा इति एतावत्पर्यन्तं संशयः। विध्यर्थवाद मंत्रांशेषु अनन्तर्भावतः न मा इति पूर्वपक्षः। पूर्वं त्रिषु त्रिविध प्रकारेण प्रामाण्यं निरूपितं, तत्र क्वापि न अन्तर्भवति इति उच्यते। विध्यर्थवाद मंत्रांशेषु अनन्तर्भावतः न मा न प्रमा। तदानीं सिद्धान्तः उच्यते अंतर्भावो विधौ विधौ अंतर्भावः अस्ति। उद्भिदा यजेत इति दृश्यते। नामत्वेन अन्वयः। उद्भिदा यजेत इत्यत्र नामत्वेन उद्भिद शब्दस्य अन्वयः वाक्ये वक्ष्यते। अतः
प्रमा एव तत् उद्भित् इति नामधेयं प्रमा एव इति श्लोके संग्रहः कृतः अधिकरणविषयस्य। अधुना अत्र वक्ष्यते इत्युक्ते इतः परं वक्ष्यते इति वा? वक्ष्यते इत्युक्ते वक्ष्यते, तत् निरूपणम् अग्रे करिष्यति किल। अधुना तु नामधेयस्य प्रामाण्यम् उक्तं, तत् कया विधया अन्वयः इत्यादि निरूपणं तु अग्रे भविष्यति। अत एव वक्ष्यते। अस्मिन् अधिकरणे तु किं निरूपितं? प्रामाण्यम् अस्ति न वा? प्रामाण्यम् अस्ति, तत् कथम् इति तु अग्रे क्रमेण निरूपयिष्यति। अत एव वक्ष्यते। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।